मेधाविनं कुरु। गुरु ब्रह्मा गुरु विष्णु गुरुरेव महेश्वरः। गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः, विद्वांसः, संस्कृतस्य कृते दत्तप्राणाः शास्त्रिणः, शास्त्रमथनैक दक्ष्याः, भारतवर्षस्य योग्यतमदायः। व्यासश्री ज्ञानदीप व्याख्यानमालायाः तृतीयं श्रोतुं न शक्यते। तृतीयं पद्यमिदं रवः सम्यक्तया नागच्छति। श्रूयते, सम्यक् आगच्छति। भवान् लेफ्ट इति कृत्वा जॉइन करोतु। व्यासश्री ज्ञानदीप व्याख्यानमालायाः इयं यात्रा, महती यात्रा प्रायशः करोना कालात् एव प्रारब्धा अस्ति। संस्कृत साहित्यस्य वाङ्मयस्य प्रायशः ये मुख्याः विषयाः भवन्ति, तेषां विषयाणां चर्चा विभिन्नेषु पर्यायेषु अस्माभिः कृता। भगवत्याः कारयित्री प्रतिभायाः भावयित्री प्रतिभायाश्च महत् आलोडनम् अस्माकं कदाचित् कविता माध्यमेन, कविगोष्ठी द्वारा, कदाचित् व्याख्यानमाला द्वारा, कदाचित् पर्यालोचन सत्र द्वारा, कदाचित् आलोचना चक्र माध्यमेन। अद्य अस्माकं भारतीय ज्ञान परंपरायाः चर्चा काले एकस्य नवीन विषयस्य चर्चा क्रियते। तत्र कविनां याः गर्भोक्तयः सन्ति, तासां गर्भोक्तीनां विषये चर्चा। किमर्थं कविनां गर्भोक्ति, तत्र मानसिकी दशा कीदृशी भवति तदा कविनां तत्पठनानन्तरं पाठकानां का दशा भवति, कीदृशः विकारः पाठकानां हृदयकन्दरे आगच्छति, तस्मिन् विषये एव चर्चा भविष्यति। तदर्थम् अस्माभिः सह प्रार्थिताः सन्ति, अस्माभिः प्रार्थिताः भवन्ति सहदेव जोशी महोदयाः। इमे सहदेव जोशी महोदयाः श्री बाबा बाबडेश्वर संस्कृत महाविद्यालयस्य एव प्राध्यापकाः सन्ति। इमे अपि अलुक्षेति नाम्ना प्रसिद्धाः सन्ति। सन्दीपनि विद्यानिकेतने कार्यरताः पोरबन्दरस्य एव गुजरात राज्ये वर्तते अयं महाविद्यालयः। ते अपि
विविध रचनासु निपुणाः सन्ति। अन्योक्ति कुसुमाञ्जलिः प्रकाश्यमान वर्तते। शतपत्री अपि तथैव पुत्रकाव्यानि वर्तते। श्रुतं मे गोपाय इति नाटकमपि आचार्याणाम् अस्ति। राष्ट्रीय अंतरराष्ट्रीय गोष्ठीषु कविता पाठं कुर्वन्ति। कविता पाठे महती श्रद्धा वर्तते। आचार्याणाम् अद्य अस्माकं प्रार्थनाम् अङ्गीकृत्य इमे आचार्याः अस्माभिः सह संयुक्ताः सन्ति। अतः व्यासस्य पक्षतः एव तेषाम् आचार्याणां वयं स्वागतं कुर्मः। अपि च भारतवर्षस्य विभिन्न क्षेत्रेषु समागताः ये विद्वांसः सन्ति, यथा आचार्या सुशीला देवी मणिपुरतः, डॉक्टर सुनील देवी गंगाधर विश्वविद्यालय संस्कृत विभागीय मुख्या, नारायण नमूदरी महोदय केरलतः, अस्माकं धर्मानंद राउत महोदय लाल बहादुर शास्त्री केंद्रीय संस्कृत विश्वविद्यालयतः, अपि च अस्माकं दुर्गा शरण रथ महोदय भवन्ति शृंगेरी परिषदा केंद्रीय संस्कृत विद्यालयस्य विश्वविद्यालयस्य इमे आचार्याः सन्ति। वेद विभागीयाः पंकज राहुल महोदय सन्ति। प्रशांत कुमार महला अस्माकं संयोजकाः भवन्ति। ये अपि रायगंज विश्वविद्यालयस्य गतिकृष्ण पाणिग्राही महोदय झारखंडतः, सावित्र सतपति मातृकल्पा महोदय पुरीतः, संतोष सुराम महोदय सुनंदा दे महोदयः इमाः सर्व पश्चिमबंगतः। अन्येपि आचार्याः अस्माभिः संयुक्ताः सन्ति, भवन्ति, भविष्यन्ति च। सर्वेषां कृते स्वागतवाक्यं व्याहरामि। इदानीं समयः सञ्जातः। अहम् अनुरुन्धे अस्माकं मङ्गलं विधातुं वैदिकमन्त्रेण आचार्यः दुर्गाशरण रथ महोदय अस्माभिः सह सन्ति, ते प्रार्थिताः सन्ति। ते इदानीम् अनुरुध्यन्ते वैदिकमङ्गलवाक्येन एव कार्यक्रमम् अग्रे सारयन्तु। आचार्याः दुर्गाशरण रथ महोदय। श्री गुरुभ्यो नमः। हरिः ओम्। वाजस्येमां प्रसवशिश्रिये दिवो मिमा च विश्वा भुवनानि सम्राट् अदित्सन्तन्दापयति प्रजानन् सन्नो रयिगो सर्वो वीरन्नियच्छतु अग्ने अच्छावदेहनः प्रतीनः सुमना भव प्रणो यच्छ सहस्रजितवग्गो हि धनदा असि सोमग्गो राजानमवसे निमन्वारो भामहे आदित्यं विष्णुगो सूर्यं ब्रह्माणं च बृहस्पतिम् प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः। हरिः ओम्। धन्यवादाः दुर्गाशरण रथ महोदयाः। अस्माकम् अन्यः सभापतयः अन्यत्र कार्ये व्यस्ताः सन्ति, आगमिष्यन्ति। अतः कालविलम्बं न कृत्वा अहमिदानीं साक्षात् गच्छामि अस्माकं जोशी महोदयं प्रति। तेषां मुखारविन्दात् संस्कृत काव्यमार्गे गर्भोक्तयः मनोविज्ञानदिशा समीक्षा इति विषयम् उदीकृत्य आचार्यः तेषां व्याख्यानम् उपस्थापयन्तु। आचार्यः सहदेव जोशी महोदय। सादरं सप्रश्रयं धन्यवादाः। निधये सर्वविद्यानां विशदे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। तां भवानीं भवानी तत्क्लेशनाश विशारदां शारदां शारदां बोधसितसिंहासनां नुमः। सूक्ष्माय शुचये तस्मै नमो वाक्तत्वतन्तवे विचित्रो यस्य विन्यासो विदधाति जगत्पटीं। कवीनां मानसं नौमि तरन्ति प्रतिभाम्भसि यत्र हंस वयांसीव भुवनानि चतुर्दश। समुपागतेभ्यः सर्वेभ्योऽपि सादरं मम अयं नमः कुसुमाञ्जलिः।
एतस्य सत्रस्य ये सदस्यस्पतयः सन्ति हरे कृष्ण शतपथि महाभागाः तान् केन विदन्ति तान् अहं सादरं प्रणतोऽस्मि। एतस्य सत्रस्य अन्ये ये सन्ति महानुभावाः प्रमोद चंद्र मिश्र महाभागाः तान् अपि अहं सादरं प्रणतोऽस्मि। समन्वयकाः तत्र भवन्तः बुद्धेश्वर षडङ्गी महाभागाः तान् अपि विदुषः अहं सादरं प्रणतोऽस्मि। ये च केऽपि स्वस्वविषयधन्याः निर्मितिनिर्माणमार्मिकाः गिर्वाणवाणी परिचरणपरायणाः देशस्य विविधेभ्यः प्रान्तेभ्यः समागताः अत्र संयुक्ताः विद्वांसः विदुष्यः श्रोतारः सन्ति तान् सर्वान् अपि प्रणिपत्य अत्र किञ्चिदहं विवक्षुरस्मि। प्रथमं तु काव्यस्य अस्माकं काचन अद्भुता परंपरा वर्तते। मम रवः सम्यक् श्रूयते मान्यः? आम् सम्यक् श्रूयते। अस्तु अस्तु। तर्हि अस्माकं संस्कृतकाव्यस्य काचन अद्भुता परंपरा वर्तते। तां परंपरां यदि वर्णयामः तर्हि इत्थं भावः स्यात्। उत्पन्ना भुवि या बभूव भगवद् वाल्मीकि वक्त्रात् पुरा यस्याः पालन पोषणे च भगवान् व्यासश्चकार स्वयं यावव्रे विदुषां वरं कविवरं श्रीकालिदासं वरं सा वागर्थ परंपरा विजयतां काव्यस्य भव्यस्य नः। सा वागर्थ परंपरा विजयतां काव्यस्य भव्यस्य नः। ईदृशी भव्या अस्माकं काव्य परंपरा। काव्य सामान्य वाक्ययोः भेदः वयं सर्वेपि जानीमः। यथा हनुमान् ब्रूते अहं लङ्कां गमिष्यामि तर्हि अत्र नास्ति किमपि काव्यत्वम्, अत्र नास्ति कश्चन चमत्कारः। परं वाल्मीकिः मुनिः आदिकविः लिखति राघवस्य शरो यथा, अहं लङ्कां गमिष्यामि राघवस्य शरो यथा। इदानीं तदेव यद्वाक्यम् अहं लङ्कां गमिष्यामि सामान्यमासीत् तद् अलङ्कार योजनया अत्यन्तम् अद्भुतं चमत्कारावहम् औचित्यम् उच्चैः कृतं वाल्मीकिना। यतोहि राघवस्य यथा शरः गच्छति, यथा रामस्य शरः गच्छति तथैव अहं गमिष्यामि। अत्र अनेके अर्थाः नाम भवन्ति। एकं तु सफलो भूत्वा प्रति आगमिष्यामि, अयमर्थः। सत्वरं गच्छामि, अयम् अपरः अर्थः। राघवस्य शरः कदापि निष्फलः न भवति इत्यादयः अनेके अर्थाः सम्भवन्ति। अतः काव्यस्य अयं कश्चन विधिः वर्तते यत्र सामान्यवाक्यं काव्यत्वेन कविभिः उदीर्यते। कवीनां काचन अद्भुता शैली वर्तते। इयं च संस्कृत साहित्य सरस्वती प्राक्कालादेव सा प्रवाहद्वयमाश्रित्य वहन्तीव दृश्यते। तस्याः प्रथमः प्रवाहः काव्यमयः, तदितरः काव्यशास्त्रमयश्च। अनेके नदीष्णाः निर्मितिनिर्माणमार्मिकाः अस्याः गुणगणगरिमाणं भाणं भाणं विराजन्ते। तेषां कवीनां ताः ताः उक्तयः चमत्कारकारिण्यः सरदय हृदयानन्दं सन्दोहं दोहं दोहं विद्वन् मुखमन्दिरेषु रममाणाः सन्ति। तद्वयं शृणुमः। काश्चन स्वभावोक्तयः भवन्ति तासु, काश्चन अलङ्कारोक्तयः भवन्ति तासु, तासु काश्चन रसोक्तयः, काश्चन वक्रोक्तयः, काश्चन नर्मोक्तयः, तथैव काश्चन गर्वोक्तयः अपि भवन्ति। अस्याः गर्वोक्तेः अत्यन्तं प्राचीना परंपरा वर्तते। वस्तुतः अस्माकं सर्वमपि वाङ्मयं वेदादेव आरभ्यते। वेदे देवानाम् उक्तयः तादृश्यः वर्तन्ते। अहं रुद्रावरुणा उभौ बिभर्मि, अहं राष्ट्री संगमनी पशूनाम्, अहमिदं करोमि, अहमित्थं करोमि इत्यादयः याः उक्तयः सन्ति। तथा एव यतोहि यथा देवानां भवति आचरणं तथैव मनुष्याणां। वेदकालादेव वस्तुतः गर्वोक्तीनाम् आरम्भः कथयितुं शक्यते। तत्र यद्यपि देवानां सामर्थ्यातिशयात् ताः गर्वोक्तयः स्वभावोक्तयः इव सन्ति,
परं तथापि गर्वभाव भरिताः सन्ति, अतः गर्वोक्ति इति वक्तुमपि नाम नातिशयोक्तिः तत्र। पुनः गर्वोक्तेः सामान्य विभाजनं यदि वयं कुर्मः तर्हि द्विधा भवति। एका भवति प्रकटस्वरूपा गर्वोक्तिः अथवा अभिधामुखा गर्वोक्तिः, अपरा भवति प्रच्छन्नस्वरूपा व्यञ्जनामुखा गर्वोक्तिः वा आवृतस्वरूपा गर्वोक्तिः वा। क्वचन कविभिः साक्षात् गर्वोक्तिः क्रियते, क्वचन कविभिः अन्योक्ति माध्यमेन व्यञ्जना माध्यमेन वा स्वकीयः यः गर्वभावः भवति सः प्रकटीक्रियते। अतः सामान्य विभाजनम् इत्थं भवति। ततोपि पुनः इयं गर्वोक्तिः द्विधा विभज्यते। तत्र कवीनां गर्वोक्तयः, काव्यगतपात्राणां गर्वोक्तयः। काव्ये यानि यानि पात्राणि भवन्ति तेषामपि गर्वोक्तयः भवति। प्रकटस्वरूपा गर्वोक्ति यथा अस्माभिः यदि काचन उदाहरणरूपेण पश्यामः तर्हि शङ्करमिश्रस्य अहम् उदाहरणं स्मरामि। यदानीं सः बाल्यावस्थायाम् आसीत् तदानीं ततः राजा निष्क्रान्तः। राजा च तं दिव्यं बालकं दृष्टवान्। स च राजा पृष्टवान्, कस्त्वं भोः? तदानीम् आत्मनः परिचयदाने शङ्करमिश्रः उक्तवान्, भवनाथ शर्मणः तर्क कवितार्किक सिंहस्य अस्य एवं विधस्य अहम् आत्मजः अस्मि इति। तदानीं विस्मितः राजा पुनः पृष्टवान्, यदि कञ्चित् श्लोकं वदतु इति। इदानीं शङ्करमिश्रस्य उत्तरं भवति, स्वकीयं श्लोकं वदामि वा कस्यचन अन्यस्य कवेः कण्ठस्थीकृतं पद्यं वदामि, अथवा साक्षात् निर्माय पद्यं वदामि। इदानीं विस्मितः राजा उक्तवान् यत् त्वं 5 वर्षदेशीयः बालः, कुत्र च काव्यरचना कुत्र च बाल्यावस्था, इदं द्वयं नाम युगपन् न सङ्घटते। अतः तदानीं शङ्करमिश्रः 5 वर्षदेशीयः बालकः उक्तवान्, बालोऽस्मि जगदानन्द न मे बाला सरस्वती, अपूर्णे 5मे वर्षे वर्णयामि जगत्त्रयम्। तादृशं सामर्थ्यं, तादृशी मनस्विता विदुषां कवीनां आसीत्। अत्र प्रकट स्वरूपा गर्वोक्ति भवति। क्वचन कविभिः प्रच्छन्न स्वरूपा गर्वोक्तिरपि क्रियते स्वकीय प्रबन्धेषु। ते कथयन्, यथा कश्चन वक्रोक्ति काव्यं लिखति तर्हि सः कथयति यद् वक्रोक्ति काव्यस्य लेखनं नाम अनेक जन्मनां पुण्यं भवति। तदानीं वक्रोक्ति काव्यस्य लेखनं संभाव्यते। इदानीं तेन यद्यपि स्वकीयस्य नामोल्लेखः न कृतः, परं स्वकीयस्य प्रशंसा तत्र विहिता। अहं वक्रोक्ति काव्यं लिखामि इति नाम मम अनेक जन्मनः पुण्यमस्ति, अनेकेषां जन्मनां पुण्योदयेन भाग्योदयेन मया एवं विधं काव्यं लिख्यते इति तैः प्रच्छन्न स्वरूपेण स्वकीयः गर्वभावः प्रकटीकृतः। माघस्य काव्ये तद् द्रष्टुं शक्यते, भारवेः काव्येऽपि तद् द्रष्टुं शक्यते। यथा किरातार्जुनीये विविक्तवर्णा हरणा सुखश्रुतिः प्रसादयन्ती हृदयान्यपि द्विषां प्रवर्तते न कृतपुण्यकर्मणां प्रसन्न गंभीरपदा सरस्वती। अत्र भारवी जगाद अकृत पुण्यकर्मणां प्रसन्न गंभीरपदा सरस्वती, ईदृशी वाणी नैव प्रवर्तते। अतः पुण्यशालिनामेव ईदृशः मुखे वाचो गृहे स्त्रियः, तत्र त्रिविक्रमभट्टस्यापि वचः स्मर्यते, भवन्ति कस्यचित् पुण्यात् मुखे वाचो गृहे स्त्रियः। तो इत्थमपि ते कवयः स्वकीयं गर्वभावं प्रकटीकुर्वन्ति, यत्र प्रच्छन्न स्वरूपेण तैः तथा उदीर्यते। कवीनां गर्वोक्तयः पुनः काव्यगत पात्राणां गर्वोक्तयः इति द्विधा विभाजनम् अस्माभिः तावत् क्रियते। तत्र काव्यगत पात्राणां गर्वोक्तीनां विषयः अत्यन्तं महीयान् वर्तते। कवीनामपि गर्वोक्तीनां विषयः महीयान्, परं न तावान् महीयान् यावान् काव्यगत पात्राणां गर्वोक्तयः। अतः अस्माभिः अद्य अस्मिन् व्याख्याने कवीनां याः गर्वोक्तयः, साहित्यकाराणां याः गर्वोक्तयः
सन्ति ताः एव अस्माभिः अत्र व्याख्यास्यन्ते। तत्र कवीनां गर्वोक्तिः अत्रापि विभाजनं चतुर्धा कर्तुं शक्यते, ततोपि शक्यते। महाकवीनां महाकाव्यकृतां गर्वोक्तयः, नाट्यकाराणां गर्वोक्तयः, काव्यशास्त्रकृतां गर्वोक्तयः, मुक्तककाराणां स्तोत्रकाराणां वा गर्वोक्तयः, प्रकीर्णाः गर्वोक्तयः, एवं विभागाः क्रियन्ते। समयानुसारमपि कर्तुं शक्यते, परम् अयम् इत्थं विभाजनं अति स्पष्टं भवति। पुनः अस्मिन् विभाजनं सौकर्यातिशयं बिभर्ति, तस्मात् अस्माभिः एवं विधं विभाजनम् अत्र कल्प्यते। तत्र तावत् प्रथमं महाकाव्यकृतां गर्वोक्तयः अस्माभिः नाम व्याख्यायन्ते। तर्हि प्रथमं यदि कस्यचन कवेः नाम स्मरणं भवति, तर्हि कस्यापि मनसि यदि संस्कृतं भवति, संस्कृतकाव्यं भवति, तर्हि प्रथमं नाम आगच्छति महाकवि कालिदासस्य। कालिदासस्यापि गर्वोक्तयः स्युः इति नाम आश्चर्यं स्यात्। विनयोक्तयः तु सन्ति एव, परं टीकाकृद्भिः ताः याः विनयोक्तयः सन्ति, विनीतोक्तयः सन्ति, ताः अपि गर्वोक्तयः एव सन्ति इति व्याख्यातमस्ति। अत्र पुनः कालिदासस्य काचन गर्वोक्तिः रघुवंशात् वयं स्मरामः। तर्हि तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः, हेम्नः संलक्ष्यते यज्ञौ विशुद्धिश्यामि कापि वा। अत्र कालिदासः स्वकीयं काव्यं सुवर्णवत् कथयति। मम काव्यस्य परीक्षा भवतु, तत्र नास्ति बाधा, परीक्षन्ताम्, तत्र नास्ति काचन बाधा। परं यदि सुवर्णस्य परीक्षा भवति तर्हि सुवर्णस्य परीक्षा अग्नौ एव भवति। तथैव मम काव्यस्य परीक्षा सन्तः कुर्वन्ति। मम सुवर्णवत् मदीयं काव्यमस्ति, सुवर्णस्य परीक्षा अन्यत्र न भवति। अतः यम्नः शुद्धिः श्यामिका वा अग्नौ संलक्ष्यते। अतः स्वकीय काव्यस्य सुवर्णवत् कथनात् अत्र गर्वभावः कालिदासस्य व्यज्यते। पुनः नाटकेऽपि पुराणमित्येव न साधु सर्वं, न चापि काव्यं नवमित्यवद्यं, सन्तः परीक्षान्यतरद् भजन्ते मूढः परप्रत्ययने बुद्धिः। स्वकीय काव्यस्य तदानीमपि भाषादीनां नाटकानि वर्तन्ते स्म। अतः कस्य आदरः मम नाटके स्यात् इति सम्भावयन् सः पुराणमित्येव न साधु सर्वं, पुराणमस्ति इति साधु अस्ति तथा न कल्पनीयं, नवीनमपि साधुतरं स्यात्। अतः स्वकीयस्य काव्यस्य एव अत्र व्याख्यानं सः करोति। मूढाः ये भवन्ति ते तथाविधं निर्णयं कुर्वन्ति, तथाविधं निष्कर्षं प्रददति यत् पुराणं साधु भवति। परं ये विद्वांसः भवन्ति ते तु परीक्ष्य अन्यतरद् भजन्ते। अतः इत्थं प्रकट गर्वोक्तिरूपेण पद्यद्वयं स्वीकर्तुं शक्यते तत्र भवतः कविकुलगुरोः कालिदासस्य। केचन कालिदासस्य टीकाकाराः प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः इत्यादिषु अपि गर्वोक्तिमेव कथयन्ति, यतः अहं करिष्यामि एव इत्यादि अर्थं ते सम्भावयन्ति। अपरं नाम अस्यां परम्परायां वयं माघस्य नाम गृह्णीमः। तर्हि माघस्य शिशुपालवधं प्रसिद्धं महाकाव्यमस्ति। तत्र अस्माभिः उक्तं यथा प्रच्छन्नरूपेण कदाचित् कविभिः गर्वभावः प्रकटीक्रियते, तत्र पद्यद्वयं द्वितीयसर्गस्य अत्र उपस्थाप्यते। एकत्र सः कथयति, बहुवपि स्वेच्छया कामं प्रकीर्णम् अभिधीयते, अनुज्जितार्थ संबंधः प्रबंधो दुरुदाहरः, तादृशः प्रबंधः सुतरां दुरुदाहरः, यत्र अनुज्जितार्थ संबंधः याथा तथ्ययुक्तः प्रबंधः दुरुदाहरः कर्तुं दुष्करः। अतः स्वकीयः शिशुपालवध प्रबंधः तादृशः
बाकी वक्तुं तु किमपि शक्यते, प्रकीर्णं वक्तुं नास्ति तत्र नैपुण्याः आवश्यकता। तदुत्तरपद्ये एव मृदीयसीमपि घनाम् अनल्पगुणकल्पितां प्रसारयन्ति कुशलाश्चित्रां वाचं पटीमिव। चित्रां पटीमिव कुशलाः वाचं प्रसारयन्ति। अत्रापि स्वकाव्यस्य नाम तत्र बोधः भवति। भारवेः अस्माभिः उक्तं यत् भारवेरपि काश्चन सन्ति। ततः रत्नाकरः हरविजयं नामकं महाकाव्यं प्रणीतवान्। तत्र सः कथयति, हरविजय महाकवे प्रतिज्ञां शृणुत कृत प्रणयो मम प्रबन्धे अपि शिशुर कवि कवि प्रभावात् भवति कविश्च महाकवि क्रमेण। अस्य मम हरविजय महाकाव्यस्य अध्ययेन शिशुः अपि कविः भवति। यदि सः कविः भवति चेत् सुकविः भवति, यदि सुकविः भवति चेत् महाकविः भवति। क्रमेण सः महाकवित्वं प्राप्नोति। केवलं हरविजय महाकाव्यस्य अध्ययन मात्रेण, यदि तेन अन्यत् शास्त्रम् अधीतं न स्यात् तदानीमपि नास्ति बाधा। परं मम हरविजयं महाकाव्यं तादृशमस्ति यस्य अध्ययनेन कोऽपि शिशुरपि कविं प्रभवितुं शक्नोति, कविं भवितुं शक्नोति इति तस्मिन् काव्ये तावान् आदरः इति। रत्नाकरस्य अपरापि रत्नाकरस्य गर्वोक्तिः अस्ति काचन। ललित मधुरा सालङ्काराः प्रसाद मनोरमः विकट यमक श्लेषोद्धार प्रबंध निरर्गला असद चित्रे मार्गे ममोद्गिरतो गिरो सखलु नृपतेश्चेतो वाचस्पतेरपि शंकते। तो अतः वाचस्पतेरपि चेतः शंकते इति रत्नाकरः आह। तदुत्तरं यथा पद्यमस्ति रत्नाकर शिवस्वामी कविरानन्दवर्धनः, तथैव शिवस्वामेः कप्पिणाभ्युदयं किञ्चन अद्भुतं महाकाव्यं प्रवर्तते। तस्मिन् सः कथयति, यद्वाणी श्रुतिमात्रकेण सुधियां चेतश्चमत्कारिणी। श्रवणमात्रेण अर्थावबोधः तु दूरस्थितः, श्रवणमात्रेण मदीया वाणी चेतश्चमत्कारिणी भवति। येना मुद्रि विरोधिनां मुखकुलं स्वोद्गार कौतूहलैः मया मदीयं यद्यपि विपक्षवृन्दं सकलमपि यया वाण्या मया जितमस्ति, तेना ज्ञान घनान्धकार पटल प्रेक्षा प्रदीपाङ्कुरं व्यातेने कृतीनां कृते सुकृतिना काव्यं शिवस्वामिना। अत्रापि निजकाव्यस्य मुक्तकण्ठं प्रशंसा तत्र भवता महाकविना शिवस्वामिना क्रियते। इत्थं रत्नाकरस्य शिवस्वामिनश्च गर्वोक्तयः अस्माभिः दृष्टाः। तदुत्तरं नाम आयाति बिल्हणस्य। बिल्हणस्य तु प्रसिद्धः, बिल्हणः गर्वोक्तौ प्रसिद्धः कश्चन कविः। बिल्हणस्य बह्व्यः गर्वोक्तयः सन्ति। तत्र अनभ्रवृष्टिः श्रवणामृतस्य सरस्वती विभ्रमजन्म भूमिः वैदर्भी रीतिः कृतिनामुदेति सौभाग्य माल प्रतिभुक् पदानां। मम ईदृशी सरस्वती वर्तते। पुनः बिल्हणः कथयति, मम काव्यं के पठन्तु, सर्वेषां मम काव्य पठने अधिकारः नास्ति। सः कथयति, रसध्वनेरध्वनिये चरन्ति। येषां रसध्वनेः ज्ञानम् अस्ति, ध्वनिमार्गस्य ये विद्वांसः सन्ति, रसध्वनेरध्वनिये चरन्ति संक्रांत वक्रोक्ति विशेष मुद्राः तेस्मत् प्रबन्धान् अवधारयन्तु। तादृशाः विद्वांसः कविता तत्त्वविदः एव अस्मत् प्रबन्धान् पठन्तु, कुर्वन्तु शेषाः सुखकाव्य पाठम्। अन्ये यदि पठितुम् इच्छन्ति चेत् पठन्तु, परं केवलं पाठमात्रं कुर्वन्तु, अर्थेषु ते नोत्सहन्ताम् इति तस्य स्वकीयं काव्यं प्रति तावान् आदरः इति बिल्हणस्य। बिल्हणस्य अन्याः अपि सन्ति गर्वोक्तयः। तत्र एकस्यां तु सः कथयति, बिन्दु द्वन्द्व तरंगिताग्र सरणिः कर्ता शिरो बिन्दुकं कर्मेति क्रम शिक्षितान्वय कला ये केपि तेभ्योऽञ्जलिः। प्रायः यैः संस्कृत अध्ययनं प्रारब्धमस्ति
ते तथा अवगच्छन्ति यद् कस्यचन शब्दस्य पृष्ठतः बिन्दुद्वयं यदि युज्यते तर्हि स शब्दः कर्तृरूपः भवति। विसर्गयोजनेन कर्तृरूपः। उपरिष्टाद् यदि एकं बिन्दु स्थाप्यते शिरोबिन्दुकं तत् कर्मरूपः शब्दः भवति। तो एवं अन्वय ज्ञानं येषाम् अन्वय ज्ञान मात्रेण ये आत्मानं कविं नाम जानन्ति ते दूरतः भवन्ति, तेभ्यः अयम् अंजलिः निबद्धः। तर्हि बिन्दुद्वन्द्व तरंगिताग्र सरणिः कर्ता शिरोबिन्दुकं कर्म इत्येव विज्ञाय इत्येव वाक्यद्वयं विलिख्य ये काव्यं मार्गे समायाताः सन्ति ते दूरतः एव भवन्तु, तैः सह अस्माकं न काचन स्पर्धा। तर्हि कैः सह बिल्हणकविः स्पर्धते? तर्हि स कथयति हेतु ग्रंथ सहस्र शाण कषण तृतीयकलंकैर्गिरां सहस्र ग्रंथ अध्ययनेन येषां वाणी अत्यन्तं शुद्धा अभूत्, तैः सह शुद्धवाग्भिः सह तृतीयकलंकैर्गिराम् अदुष्टवाग्भिः सह हेतु ग्रंथ सहस्रशाण कषण तृतीयकलंकैर्गिराम् उल्लासैर्कवयन्ति बिल्हण कवि तेष्वेव सन्नह्यते, तैः सह एव मदीया स्पर्धा भवतु। तर्हि बिल्हण कवेः एतादृश्यः मनोहराः चेतश्चमत्कारिण्यः गर्वोक्तयः सन्ति। एकत्र तु सः राजानमपि कथयति सर्वस्वं गृहवर्ति कुन्तलपतिर्गृह्णातु तन्मे पुनः भाण्डागार मखण्डमेव हृदये जागर्ति सारस्वतम्। राजा यदि तथा विचारयति यद् बिल्हणस्य अहं सर्वस्वम् अपहरामि चेत् अपहरतु, मम गृहे यद्यद् वस्तु वर्तते तत् सकलम् अपहरतु, तथापि मम दारिद्र्यं नास्ति, यतोहि मम हृदये सारस्वतं वैभवं जागर्ति। सर्वस्वं गृहवर्ति कुन्तलपतिर्गृह्णातु, तेनापि मम कापि हानिः नास्ति, यावत् सारस्वत वैभवं मम अस्ति तावत् मम हानिः नास्ति। यः चाणक्यस्य मुद्रा राक्षसे तावत् किमपि वचः काव्यगत पात्राणामपि अस्माभिः उक्तं यद् गर्वोक्तयः भवन्ति, तत्र सः कथयन् चाणक्यः कथयति मुद्रा राक्षसे ये याताः किमपि प्रधार्य हृदये पूर्वं गताः एव ते, ये अस्मत् दलात् गताः ते तु गताः एव, तैः विचारितमेव आसीत् यद् अस्माभिः गमनं कर्तव्यम्, ये तिष्ठन्ति भवन्तु तेऽपि गमने कामं प्रकामोद्यमाः, मम सेनायाम् इदानीं ये सन्ति तेऽपि यदि गमनोत्सुकाः सन्ति तेऽपि यदि गन्तुमिच्छन्ति गच्छन्तु, नास्ति कापि बाधा। एका केवलमेव साधन विधौ सेना शतेभ्योऽधिका नन्दोन्मूलन दृष्टि वीर्य महिमा बुद्धिस्तु मागान् मम, इयं ममैका बुद्धिः मा गच्छतु। कीदृशी बुद्धिः? सेना शतेभ्योऽधिका, सेना शतेभ्योऽपि इयम् अधिका अस्ति, न केनचिदपि नन्दस्य कुलस्य नाशः दृष्टः, अनया बुद्ध्या नन्दकुलस्य नाशः दृष्टः, अतः इयं मागा अन्यत् सकलमपि गच्छतु, नास्ति बाधा। इत्थं बिल्हणोऽपि सर्वस्वं गृहवर्ति कुन्तलपतिर्गृह्णातु। तर्हि स्वकीय काव्य विषये गर्वोक्तिं बहुविधां बिल्हणः लिखति। तदुत्तरं कल्हणः अपि राजतरङ्गिन्यां लिखति श्लाघ्यः स एव गुणवान् रागद्वेष बहिष्कृता भूतार्थ कथने यस्य स्थेयस्येव सरस्वती। यदानीम् इतिहास लेखनं कर्तव्यं भवति, भूतार्थ कथनं कर्तव्यं भवति, तदानीं स एव श्लाघ्यः भवति, याथा तथ्यं नाम रक्षति, केवलं स्वस्वामिनः स्वकीयं स्वच्छं लिखति, स्वकीयं सुखकरं लिखति, तथा न, यथा तथं यथा घटितम् अस्ति तथैव यः लिखति स एव स्थेयस्येव सरस्वती, यस्य तटस्था सरस्वती यस्य भवति सः श्लाघ्यः भवति। मम ईदृशी तटस्था सरस्वती वर्तते, अतः अहं तेषु अस्मि इत्येव तस्य भावः भवति। तदनु मंखक कविः अस्माभिः स्मर्यते। श्रीकंठचरितम् अद्भुतं काव्यं श्रीमता मंखक कविना विरचितमस्ति। तत्र सः कथयति
मेण्ठे स्वर्द्विरदाधिरोहिणी। मेण्ठः भर्तृमेण्ठः, भर्तृमेण्ठः इदानीं स्वर्गं गतः। स्वर्द्विरदाधिरोहिणी, स्वर्ग हस्तिनः उपरि आरुह्य सः स्वर्गं गतः। वशं याते सुबन्धौ विधेः, सुबन्धुः विधिना इदानीं वशं कृतः, सुबन्धुः अपि मृतः इत्यर्थः। शान्ते हन्त च भारवौ, अत्र तेन क्रियापदानामपि तथाविधः प्रयोगः कृतः अस्ति। यदि भारविः अत्र भा अस्ति, अतः सः कथयति शान्ते भारवौ, शान्ते शमिते, सूर्ये शमिते, अथवा भारवौ भारवी कविः कवौ भारवे शमिते नाम स्वर्गं गते, विघटिते बाणे विषाद स्पृशः। बाणोऽपि दुःखितः विघटितः, इदानीं कालस्य वशं गतः, कालेन कवलीकृतः इति। ईदृश्यां स्थित्यां वाग्देव्या विरमन्तु मन्तु विधुरा, द्राग्द्रष्टयश्चेष्टते शिष्टः कश्चन स प्रसादयति तां, यद्वाणी सद्वाणिनी। मम वाणिनी तादृशी नर्तकी अस्ति, सा एव वाग्देव्याः प्रसादनं कर्तुं जानाति। इदानीं मदन्तरः न कश्चन तावान् बुधः तावान् कविः यः तस्याः प्रसादनं कर्तुं चेष्टते, प्रसादनं कर्तुं समर्थः वा। अतः मंखकस्य इयं गर्वोक्तिः। मंखकस्य अपराः अपि गर्वोक्तयः सन्ति, परं कालः अल्पीयान् वस्तुजातं च महीयः, अतः अस्माभिः एका एव गर्वोक्तिः मंखकस्य अत्र प्रकाश्यते। तदुत्तरं श्रीहर्षस्य गर्वोक्तयः तु अत्यन्तं प्रसिद्धाः। नैषधकारस्य सः कथयति, साहित्ये सुकुमार वस्तुनि दृढ न्यायग्रह ग्रंथिले, तर्के वा मयि संविधा तरि समं लीलायते भारती। इति नास्ति यत् काव्यशास्त्र काव्यं लेखितुमेव अस्माकं सरस्वती प्रवर्तते। न्यायं न्यायशास्त्रं भवतु, तर्कशास्त्रं भवतु, कठिनातिकठिनं किमपि शास्त्रं भवतु, सर्वेषु शास्त्रेषु मम सरस्वती समान लीला वर्तते। सर्वत्र अपि सरस्वती मम प्रवर्तते। किमपि शास्त्रं भवतु, तत्र शास्त्रस्य बाधा नास्ति, सर्वत्र सरस्वती प्रवर्तते। साहित्ये सुकुमार वस्तुनि भवतु, दृढे न्यायग्रह ग्रंथिले, कठिने वा परुषे शास्त्रे न्यायेषु वा सुकुमारे साहित्ये वा समानमेव लीलां मम सरस्वती करोति, समानमेव प्रेमाणं मम सरस्वती बिभर्ति। सा कथयति, शय्या वास्तु मृदुतर छदवती, दर्भांकुरैरास्तृता, भूमिर्वा हृदयंगमो यदि पतिस्तुल्यारतिर्योषिताम्। कन्यकानां समाना एव रुचिः भवति, यदि पतिः प्रियः भवति, सा स्थानजातं न विलोकयते कन्यका। अयं किं प्रासादे निवसति वा क्षेत्रे निवसति, कुत्र निवसति इत्यादिकं सा न मीमांसते तावत्। परं यदि प्रियतमः भवति तर्हि प्रियतमानां तावती मतिः न भवति। यत्किमपि तस्य वैभवजातं नालोक्यते, तस्य समाना एव रतिः तस्याः भवति। तथैव सरस्वत्याः मयि समाना रतिः। शास्त्रं यत्किमपि भवतु, तत्र शास्त्रस्य बाधा नास्ति। अन्यत्र सः नैषधे ग्रंथिरिह क्वचिदपि न्यासी प्रयत्नान् मया प्राज्ञं मन्यमना हठेन पठिति मास्मिन् खलः खेलतु। मया नाम जानता एव कुत्रचित् नैषध काव्य काठिन्यं कल्पितमस्ति। क्वचन ग्रंथयः स्थापिताः सन्ति। यतोहि स्वात्मानं प्राज्ञं मन्यमनः, यः खलः अस्ति दुर्जनः, स एतत् काव्यं न पठतु, तस्य बुद्धौ अस्य अर्थ प्रकाशनमपि न जनिष्यते इति एतस्य तात्पर्यमस्ति। तथा काठिन्यं मया तत्र कल्पितमस्ति यत् सः अवगन्तुं न शक्ष्यति। अतः खलः दुर्जनः स्व आत्मानं धन्यं मन्यमानः मदीयं काव्यं न पठतु। यश्च श्रद्धाराध्य गुरो श्लथीकृत दृढ ग्रंथि समासादयेत्
एतत् काव्य रसोर्मि मज्जन सुख व्यासज्जनम सज्जनः सज्जनः आराधित गुरुः सच्छिष्यः एव मदीये काव्ये रतिं कुरुतात् इति तस्य भावः। महाकाव्ये अग्रे चक्रपाणि विजयं महाकाव्यं तत्र भवतो भट्टलक्ष्मीधरस्य अद्भुतं महाकाव्यं वर्तते। तत्र सः कथयति आकर्ण्यतां काव्यमिदं मदीयं जितं यदप्यादि कवि प्रबन्धैः भास्वन् निरस्तद्युतिमण्डलोऽपि सुधामयः किन्न दिवातनेन्दुः। यद्यपि आदिकवि प्रबन्धैः वाल्मीकि व्यासादिभिः सकलमपि व्यासोच्छिष्टं जगत् सर्वम् इत्यादिकं वयं ब्रूमः, बाणोच्छिष्टं जगत् सर्वम् इत्यादिकं ब्रूमः। तर्हि आदिकविभिः यद्यपि जितमस्ति तथापि अस्माभिः काव्यं न लिख्यताम् इति न। यतः यद्यपि प्रभात समये सूर्येण चन्द्रः जीयते तथापि चन्द्रस्तु अमृतमयः एव भवति, चन्द्रस्तु शीतकरः एव भवति। दिवातनः अपि चन्द्रः अमृतमयः भवति। तावता प्रकाशेन युक्तः न भवति, तावत्या कान्त्या युक्तः न भवति, तथापि सः अमृतमयस्तु भवत्येव। तथैव मम काव्यम् आनन्दकरं तु स्यादेव, अमृतकरं तु स्यादेव। अतः एतत् नितरां सेव्यमेवास्ति इति तत्र महाकवेः वचः। राजतरङ्गिणी द्वितीयस्य प्रणेतुः जोनराजस्यापि क्वचन वाक्यमस्ति काव्यं श्रुतमपि प्रीत्ये नाबोधोपहतात्मनां हीनदन्तबलस्येक्षुर्मुखे न्यस्तः करोतु किम्। अनेन सम्यक्तया उक्तं तद् यस्य दन्ताः न सन्ति अथवा दन्ताः सन्ति परं तादृशाः कठिनाः दन्ताः न सन्ति। यथा वृद्धस्य दन्ताः भवन्ति, यथा बालकस्य दन्ताः भवन्ति, सुकुमाराः दन्ताः भवन्ति, तथा दन्ताः यस्य सन्ति सः इक्षुदण्डस्य रसं ग्रहीतुं न शक्नोति। इक्षुदण्डस्य रसं ग्रहीतुं तस्य आस्वादनं कर्तुं तु कश्चन तादृशः जनः अपेक्षते यस्य दन्ताः खराः भवन्ति, तीक्ष्णाः भवन्ति, निशिताः भवन्ति। निशितदन्तः कश्चन प्रवर्तते तस्य रसास्वादनं कर्तुं। तथैव ये निशितबुद्धयः सन्ति, कुशाग्रमतयः सन्ति, त एव मम काव्यस्य आस्वादनं कर्तुं प्रभवन्ति। अन्ये आस्वादनं कर्तुं नैव प्रभवेयुः। अतः मम काव्यस्य दोषः नास्ति, परं तेषाम् आस्वादकानां दोषः यत् तेषां तावत् पाण्डित्यं नास्ति यत्ते मम काव्यम् अवगच्छेयुः इति तत्र तस्य गर्वोक्तयः। मल्लिनाथस्यापि गणपतिशास्त्रिणा रघुनाथचरितं काव्यं प्रकाशितम् अस्ति। तत्र यद्यपि गणपतिशास्त्रिणः न तावान् विश्वासः यदयं मल्लिनाथस्य तस्यैव मल्लिनाथस्य येन पञ्चमहाकाव्य टीकाकर्तुः एव मल्लिनाथस्य वा कस्यचन अन्यस्य मल्लिनाथस्य इति निश्चितं नास्ति। परं तैः तत्र उक्तं यत् इयं मल्लिनाथस्य कृतिरस्ति इति। मल्लिनाथः अपि स्वकीय व्याख्यायाः आरम्भे गर्वोक्तिं करोति। सः कथयति वाणीं काणभुजी मजी गणदवा शासीच्च वैयासकीम् अन्तस्तन्त्रमरौस्त पन्नगगवि गुम्फेषु चाजागरित् वाचा माच कलद्रहस्यमखिलं यशाक्ष पादस्फुरां लोके भूद् यदुपज्ञमेव विदुषां सौजन्यजन्यं यशः। यद् विदुषाम् उपज्ञं यशः लोके अभूत् तद् मम सौजन्यजन्यम्। अहं सज्जनतां बिभर्मि एतस्मात् ते स्वात्मानं विद्वांसं कथयन्ति। ते यशः उपार्जयन्ति स्वकीय याभिः रचनाभिः यशः अत एव उपार्जयितुं ते प्रभवन्ति यत् अहं सज्जनः अस्मि, अहं सौजन्यं बिभ्राणः प्रवर्ते, अतः एव ते यशः बिभर्ति। यदि अहं धार्ष्ट्यम् आचरामि, अहं सौजन्यं परित्यजामि, तर्हि तेषां विद्वत्ता इदानीमेव परास्ता स्यात्, सर्वेपि विद्वांसः मया विजिताः स्यात्। अतः तेषां यत्किमपि यशः अभूत् तद् मम सौजन्यजन्यं यशः इति मल्लिनाथेनाभाणि तत्र। महाकवीनां महाकाव्यकृतां गर्वोक्तयः अस्माभिः दृष्टाः।
अपरेपि नाट्यकृतामपि गर्वोक्तयः द्रष्टुं शक्यते। यथा प्रसिद्ध उत्तररामचरितस्य भवभूतेः गर्वोक्ति। भवभूतिः मालती माधवे लिखति, ये नाम केचिदिह नो प्रथयन्त्यवज्ञां जानन्तु ते किमपि तान् प्रति नैष यत्नः। ते किमपि जानन्तु, तान् प्रति यत्नः नास्ति। ये अस्माकम् अवधीर्णं कुर्वन्ति, अपमानं कुर्वन्ति, ते तान् प्रति अयं यत्नः नास्ति। उत्पत्स्यतेऽस्ति मम कोऽपि समान भर्ता, कालो ह्ययं निरवधिर् विपुला च पृथ्वी। अतः नास्ति बाधा। अयं मनस्विनी उक्तिः भवभूतेः। अपरापि यस्य वाग्वश्येवानुवर्तते, उत्तररामचरितेऽपि यस्य वाग्वश्येवानुवर्तते इति भवभूतेः गर्वोक्तिः वर्तते। मुरारी अनर्घराघवं प्रणीतवान्, तस्य तु अत्यन्तं चमत्कार युक्ता गर्वोक्तिः अस्ति। अत्यन्तं साधीयसी, अत्यन्तं आनन्दं कुर्वाणा गर्वोक्तिः। दैवीं वाचमुपासते तु बहवः, सारं हि सारस्वतं जानीते नितरामसौ गुरुकुल क्लिष्टो मुरारिः कविः। बहवः जनाः सन्ति ये संस्कृतम् अधीयते, परं तेषु संस्कृतस्य देववाण्याः गिर्वाणवाण्याः सारस्वतं तत्त्वं जानीते गुरुकुल क्लिष्टः। बहुभिः गुरुभिः क्लिष्टः क्लेशितः, बहुभिः गुरुभिः क्लेशितः मुरारी कविः, येन सम्यक्तया प्रयत्नः कृतः अस्ति, परिश्रमातिशयः विहितः अस्ति। तादृशः मुरारी कविः जानाति सारस्वतं वैभवं, मुरारी कविः जानाति। अन्ये तु तावत् न जानन्ति यावत् मुरारिः जानाति इति। अपरस्मिन् उत्तरार्धे सः दृष्टान्तम् उपन्यस्यति। अब्धिर्लङ्घित एव वानर भटैः, किं त्वस्य गम्भीरताम् आपाताल निमग्न पीवरतनुर्जानाति मन्थाचलः। समुद्रस्तु वानरैरपि नाम लङ्घितः, परं समुद्रः कियान् गम्भीरः इति प्रष्टव्यं स्यात् चेत् मन्थाचलः प्रष्टव्यः। मन्दराचलः जानाति समुद्रस्य गाम्भीर्यम्, अतः समुद्रस्य गाम्भीर्यं मन्दराचलः जानाति, न तु वानराः। कपयः किं जानन्तु समुद्रस्य किं गाम्भीर्यम् अस्ति। अतः यदि सारस्वत समुद्रस्य गाम्भीर्यं यदि जिज्ञासितं स्यात् तर्हि मुरारिः प्रष्टव्यः भवति। सः आत्मानं मन्थाचलं कथयति। राजशेखरोऽपि बालरामायणे आत्मानं कथयति यत् आदौ वाल्मीकि भव बभूव वाल्मीकि भव पुरा कविः, ततः प्रपेदे भुवि भर्तृमेण्ठतां, ततः स्थितो यो भवभूतिरेखया सवर्तते सम्प्रति राजशेखरः। चतुर्थं जन्म राजशेखर रूपेण वर्तते इति। प्रसन्न राघव कृतः नाट्यकृतः जयदेवस्यापि काचन अत्यन्तं प्रसिद्धा गर्वोक्तिः वर्तते। येषां कोमल काव्य कौशल कला लीलावती भारती, तेषां कर्कश तर्क वक्र वचनोद्गारेऽपि किं हीयते। नैषधकारवदेव अस्यापि भावः अस्ति। ये कान्ता कुच मंडले कररुहा सानंद मारोपिता, तैः किं मत्त करीन्द्र कुंभ शिखरे आरोपणीय शरः। सः कथयति यः राजा भवति, राजा तु युद्धेऽपि वीरः भवति। युद्धे गच्छति चेत् मुष्टिप्रहारेण हस्तिनः दण्डविदारणं कर्तुं जानाति। यदि गृहे गच्छति, स्वकीये अन्तःपुरे गच्छति, तर्हि राज्ञ्याः प्रसादनं कथं कर्तव्यं, राज्ञी कथं नाम तस्याः नयः कथं कर्तव्यः, प्रणयः कथं कर्तव्यः। शृङ्गारेऽपि राज्ञः वीरस्य तावत् सामर्थ्यं भवति, युद्धेऽपि सङ्गरेऽपि तस्य, शृङ्गारेऽपि सङ्गरेऽपि उभयत्र तस्य सामर्थ्यं समानं भवति। यः कश्चन वीरः भवति, न तु शृङ्गारे तस्य सामर्थ्यं उदास्ते, न तु पुनः युद्धे उदास्ते। उभयत्रापि समानं सामर्थ्यं वीरस्य भवति। तथैव अस्मदृशां कवीनां सामर्थ्यं सर्वेषु शास्त्रेषु समानमेव प्रवर्तते इति तस्य भावः। भट्टनारायणस्यापि अन्ते वैणिसंहारान्ते काव्यालाप सुभाषित व्यसनिनादि गर्वोक्तिः वर्तते। विज्जिकायाः अत्यन्तं प्रसिद्धाः
गर्वोक्ति गर्वोक्ति द्वयं वस्तुतः विज्जिकायाः अति प्रसिद्धं। तेन कौमुदी महोत्सवं नाटकं कवयित्र्या प्रणीतमस्ति। सा कथयति नीलोत्पलदलश्यामां विज्जिकां माम् अजानता वृथैव दण्डिना प्रोक्ता सर्वशुक्ला सरस्वती। दण्डिनः ज्ञानं कदाचित् न स्यात् यत् स उक्तवान् सर्वशुक्ला सरस्वती, परं सरस्वती सर्वशुक्ला नास्ति, सा तु नीलोत्पलदलश्यामा वर्तते। सा विज्जिका आत्मानं सरस्वतीं कथयति, तो माम् अजानता तेन दण्डिना सरस्वती सर्वशुक्ला भणिता इति। अन्यत्र सा कथयति मम दृष्टौ अहं तु त्रीनेव जनान् कविन् मन्ये इति। त्रयः एव कवयः सन्ति सम्पूर्णेऽपि संसारे। एको भूर्नलिनात् कमलोद्भवः ब्रह्मा, एको भूर्नलिनात् ततश्च पुलिनात् व्यासः द्वैपायनः, एको भूर्नलिनात् ततश्च पुलिनात् वल्मीकतश्चापरः वाल्मीकिः। ते सर्वे कवयः विशुद्धमतयः तेभ्यो महद्भ्यो नमः। एते त्रयः कवयः सन्ति, तानहं सादरं प्रणतास्मि। अर्वाञ्चो यदि गद्य पद्य रचना गर्वं समा तन्वते तेषां मूर्ध्नि वहामि वामचरणं कर्णाट राजप्रिया। सा कथयति यद् अर्वाचीनाः यदि आत्मानं कविं कथयन्ति तर्हि तेषां मूर्धनि तेषां शिरसि वामचरणं वहामि, पादप्रहारं करोमि, तत्रापि दक्षिणचरणं न वहामि। दक्षिणचरण पात्रता तेषां नास्ति, यतः वामचरणं वहामि इति विज्जिकया तत्र गर्वोक्ति माध्यमेन कीदृशी मनस्विता कविनां भवति वयं पश्यामः। राजानमपि ते उपालभन्ते। महिम भट्टस्यापि काचन प्रसिद्धा गर्वोक्तिः अस्ति। युक्तो यमात्मसदृशान् प्रतिमे प्रयत्नः। महिम भट्टः व्यक्ति विवेकं प्रणीतवान्। तत्र स कथयति नास्त्येव तत् जगति सर्वमनोहरं यत् केचित् ज्वलन्ति विकसन्त्यपरे निमीलन्त्यन्ये यदभ्युदय भाजि जगत् प्रदीपे। यदानीं सूर्योदयः भवति तदा केचन ज्वलन्ति, सूर्यकान्तमणयः ये भवन्ति ते तेजोद्वेषात् ज्वलन्ति। केचन कमलसदृशाः पद्मसदृशाः विकसन्त्यपि, केचन निमीलन्त्यपि, कुमुदसदृशाः रात्रिविकासिन्यः विकासिनः कमलानि विकासिन्यः कमलिन्यः वा कुमुदानि निमीलयन्ति, पद्मानि विकसन्ति, सूर्यकान्त सदृशाः मणयः ज्वलन्ति। अतः यदानीं सूर्योदयः भवति तदानीं त्रिविधाः जनाः भवन्ति, केचन ज्वलन्ति, केचन विकसन्ति, केचन निमीलयन्ति। तथैव मम वैदुष्योदयेऽपि ईदृशाः स्युः। मम इदानीं शास्त्रसूर्योदयः समभूत्। इदानीं केचन ज्वलन्ति, केचन विकसन्ति, केचन निमीलयन्ति, महोबाधा नास्ति इति। मुक्तककर्तॄणां स्तोत्रकाव्यकर्तॄणामपि गर्वोक्तयः प्रसिद्धाः प्रवर्तन्ते। तेषु वेदान्तदेशिकस्य वैराग्यपञ्चकम् अद्भुतं स्तोत्रमस्ति। 5 श्लोकाः सन्ति, परं तत्र प्रथमश्लोके एव राजानं उपालभमानः कविः ब्रूते शोणी कोण शतांश पालन कलत् दुर्वार गर्वानल क्षुभ्यत् क्षुद्र महेन्द्र चाटु रचनां धन्यां न मन्यामहे। पृथिव्याः एकदेशस्य शासनं कृत्वा यः अखर्वं गर्वं बिभर्ति तस्य राज्ञः चाटुरचनायां वयं नोत्साहामहे। तत्र अस्माकं प्रीतिः नास्ति, चाटुरचनायाम् अस्माकम् उत्साहः नास्ति। न धन्यां मन्यामहे। क्षुद्रराज्ञः का नाम स्तुतिर्भवतु। वयं क्षुद्रस्य स्तुतिं कर्तुं न कवयः, तर्हि कस्य स्तुतिं वयं कुर्मः? तर्हि सः कथयति दाना मुष्टिमुचे कुचेल मुनये दत्ते स्म वित्ते शताम्। दाना मुष्टिमुचे भगवतः कृष्णस्य सः कथयति स्वमित्राय सुदाम्ने दाना मुष्टिमुचे केवलम् एकमुष्टि मात्रेण अन्नेन सकलं वित्तेशतां कुबेर सदृशं वैभवं येन प्रदत्तं तस्य भगवतः विष्णोः सपुनरमानि अमानि मानदो मान्यो तस्य अमानिनः
भगवतः विष्णोः स्तुतिं देवं सेवितुमेव निश्चिनुमहे योऽसौ मुरारिः पुरा दाना मुष्टि मुचे कुचेल मुनये दत्ते स्म वित्तेशताम्। कुचेल मुनये यस्य वस्त्राण्यपि जर्जरितानि आसन् तादृशाय मुनये कुबेरस्य वैभवमदात् तस्य स्तुतिं वयं कुर्मः। केवलं पृथिव्याः एकदेशस्य शासनात् गर्वोद्गताः उत्स्कन्धकाः ये भ्रमन्ति तादृशाः राजानः नास्माकं स्तुतिविषयाः इति। तत्र पुनः मुक्तककारेषु भर्तृहरेः अपि अन्योक्तिमाध्यमेन गर्वोक्तयः सन्ति। यथा क्षुत्क्षामोऽपि जराकृशोऽपि प्रसिद्धः श्लोकः लाङ्गूलचालन मदश्चरणाव पातम् इत्यादि। भट्टभल्लटस्यापि गर्वोक्तयः सन्ति। ताः अपि अन्योक्ति संवलिता गर्वोक्तयः भल्लटस्य। एका तु अत्यन्तं सुप्रसिद्धा यत्र भल्लटः कथयति आबद्ध कृत्रिम सटा जटिलांश भित्तिः आरोपितो यदि पदं मृगवैरिणस्वा मत्तेभ कुंभतट पाटन लंपटस्य नादं करिष्यति कथं हरिणातिपस्य। यदि कुक्कुरः कश्चन श्वा यदि सिंहस्य पदे आरोप्यते, सिंहस्य पदवीम् आरूढः क्रियते, तर्हि तस्य नादं कथं करिष्यति। अत्र सः कथयति यद् केवलं यैः सम्मानः समधिगतः तदेव धन्याः न भवन्ति, असम्मानिताः अपि क्वचन कोडस्थिताः अस्मादृशाः सिंहाः सन्ति। अतः दानार्थिनो मधुकरा यदि कर्णताले दूरीकृता करिवरेण मदान्त बुद्ध्या तस्यैव गण्डयुग मंडन हानिरेषा भृंगा पुनर्विकच पद्मवने चरन्ति। एतादृशः सुमधुराः गर्वोक्तयः तत्र भवतो। पल्लटस्य कथावस्तु अपि तादृशं वर्तते यत् सः राजभिः पीडितः आसीत् इति। डिण्डिम कविः कोकिल सन्देशं प्रणीतवान्, तस्यापि सुप्रसिद्धाः गर्वोक्तयः सन्ति। तत्र सः कथयति एकद्व्यक्षर कष्टिपिष्टि घटना संजात गर्वोद्धतः वाक्यद्वयं विलिख्य आत्मानं कविं कथयन्ति। एकद्व्यक्षर कष्टिपिष्टि घटना संजात गर्वोद्धतः कल्था मात्र कुविन्दकः कुकवयः सज्जन्ति लज्जामुचः। ते निस्त्रपाः सन्ति, निरपत्रपाः सन्ति, निर्लज्जाः सन्ति। वाक्यद्वयं विलिख्य आत्मानं कविं कथयन्ति। पुनः अहं कीदृशः तर्हि स्वर्गा नर्गल निर्गल सुरसरित् पाठ प्रपात प्रथा प्रत्याख्यान पटीयसापि वचसा जिह्रेति जिह्वा मम। सुरतरङ्गिन्याः यथा धारा प्रवाहः अस्ति तथैव मम वाण्याः धारा प्रवाहः, तथापि मम जिह्वा जिह्रेति लज्जाम् अनुभवति। तथा साक्षात् आत्मनः कथनं कर्तुं न प्रवर्तते इति डिण्डिम कविः कथयति। लोलालक्ष्म्याः कवयित्र्याः अपि काचन गर्वोक्तिः मधुरा प्रवर्तते। सा कथयति वयमिह पदविद्यां तन्त्रमान्वीक्षिकीं वा यदि पथि विपथे वा वर्तयामः सपन्था उदयति दिशि यस्यां भानुमान् सैव पूर्वा न हि तरणिरुदीते दिक्पराधीन वृत्तिः। यस्यां दिशि सूर्यः उदेति सा पूर्वा कथ्यते, पूर्वस्यां दिशि सूर्यः उदेति इति न भवति। अतः शास्त्रस्य यथा निर्णयं वयं कुर्मः, शास्त्रस्य प्रणयनम् अस्मदधीनं, शास्त्रस्य गतिः अस्मदधीना प्रवर्तते। यथा तन्त्रशास्त्रं वयं नयामः तथा तन्त्रशास्त्रस्य गतिः, यथा व्याकरणं वयं जानीमः तथा व्याकरणस्य गतिः वर्तते। इत्थं अत्यन्तं सुमधुरा गर्वोक्तिः लोलालक्ष्म्याः कवयित्र्याः वर्तते। इदानीं पंडितराज जगन्नाथं प्रति गच्छामः। पंडितराज जगन्नाथस्य गर्वोक्तीनां विषये तु अहं जाने स्वतन्त्रं व्याख्यानं कर्तुं शक्यते। तादृश्यः अनेकाः गर्वोक्तयः सुमधुराः अनेन कविना प्रणीता। गर्वोक्तीनां विषये यावान् जगन्नाथः प्रसिद्धः तावान् अहं मन्ये न कश्चन अन्यः कविः प्रसिद्धः स्यात्। एकत्र सः कथयति आमूलाद् रत्नसानोर् मलय वलयिताद् आचकूलात् पयोदे
यावन्तः सन्ति काव्य प्रणयन पटवः ते निशङ्कं वदन्तु वाचामाचार्यतायाः पदमनुभवितुं कोऽस्ति धन्यो मदन्यः। दक्षिणाब्धेः हिमालयं यावत् ये सन्ति ते समक्षम् आगच्छन्ति। पश्यामः कः आचार्यतायाः पदमनुभवितुं मादृशः धन्यः। रत्नानाम् अहमेक एव भुवने को वा परो मादृशः। सः आत्मानं रत्नं कथयति। अपरत्र सः कथयति अनाराध्य कालीम् अनास्वाद्य गौड़ीम् विना मंत्र तंत्रं विना शब्द चौर्यम्। अनाराध्य कालीमिति कालिदासः उपालम्बनं कालिदासाय उपालम्बः दीयते। अनास्वाद्य गौड़ीम् इति बाणादिभ्यः उपालम्बः दीयते। विना मंत्र तंत्रं हर्षादिभ्यः उपालम्बः दीयते। विना शब्द चौर्यं माघादिभ्यः उपालम्बः दीयते। विरंचि प्रपंचे प्रबंधं प्रयोक्तुं प्रवक्तुं प्रशस्तं विरंचि प्रपंचे मदन्यः कविः कः। इदम् अकृत्वापि अस्माकं कविता प्रवर्तते। वस्तुतः स कथयति मम कविता स्वाभाविकी वर्तते। आराधनेन जाता कविता नास्ति, कस्यचन शब्दचौर्येण जाता कविता नास्ति। अतः अत्यन्तं नैसर्गिकी निसर्गोज्वलः मम प्रबन्धः इति स कथयति। एकत्र स कथयति कवयति पंडितराजे कवयन्त्यन्येऽपि कवयः नृत्यति पिनाकपाणौ नृत्यन्ति भूतगणाः अपि। अन्ये ये सन्ति ते भूतगणाः सन्ति। अहं शिववदस्मि। शिवः अपि नृत्यति भूतगणाः अपि नृत्यन्ति। जगन्नाथः अपि कवयति अन्येऽपि कवयन्ति। परम् अयमेव भेदः द्वयोः। कीदृशी तत्र नाम दृष्टान्तालङ्कारः तत्र भवति। अन्यत्र सः किं सेव्यते सुमनसां मनसापि गन्धः कस्तूरिका जनन शक्ति भृता मृगेण। मया सकलम् उदाहरणादिकं नूतनं निर्माय रसगंगाधरे स्थाप्यते। कस्यचन उदाहरण स्वरूपेण श्लोकः न नीयते। यतोहि कस्तूरिका मृगः सुमनसां पुष्पाणां सुगन्धं न सेवते, तस्य गर्भे कस्तूरिका भवति। अतः यस्य गर्भे कस्तूरिका भवति तस्य कृते पुष्पाणां सौरभः अनपेक्षित एव। अतः अहं कस्तूरिका मृगः, अन्ये च कवयः सन्ति ते सामान्य पुष्पाणि सन्ति इति तस्य कथनस्य तात्पर्यम्। एकत्र स कथयति तद् परिष्कुर्वन् त्वर्थान् सरदय धुरीणा कतिपये तथापि क्लेशो मे कथमपि गतार्थो न भविता। किमिन्द्रा संक्षोभं विदधतु पयोदे पुनरिमे किमे ते नायासो भवति विफलो मंदरगिरेः। यथा समुद्र मंथनावसरे मंदराचलस्य प्रयत्नः आसीत्। स कथयति यदि साहित्य समुद्रस्य मंथनं कर्तव्यं तर्हि मादृशः मंथाचलः अपेक्षितः। मंदराचलः एव अमृतं बहिरानेतुं प्रभवति, रत्नानि बहिरानेतुं प्रभवन्ति। मत्स्याः इतस्ततः कूर्दन्ति, तैः अमृतानयनं न भवति। अन्ये कवयः मत्स्याः सन्ति, ते कूर्दनं कुर्वन्तु नाम संक्षोभं कुर्वन्तु नाम तैः अमृतोपलब्धिर्न शक्यते। यदि साहित्य समुद्रात् अमृतम् अपेक्षितम् अस्ति तर्हि जगन्नाथ सदृशः कश्चन मन्थाचलः अपेक्षितः भवेत्। मन्थाचलस्य यत्नः कदापि विफलः न भवति, अमृतं तेन बहिरुन्नीयते। अतः मम मन्थाचलवत् मम स्थितिः अस्ति। एकत्र तु स भगवतीं सरस्वतीमपि कथ गिरां देवी वीणा गुणरणन हीनादरकरा। सरस्वती वीणाम् अपहाय मम काव्यस्य यदीयानां वाचाम् अमृतमयम् आचामतिरसं मम वाचः आचमनं करोति इति सः कथयति। जगन्नाथस्य इत्थं बहुविधाः गर्वोक्तयः सन्ति। ततः रेवाप्रसाद द्विवेदी महाभागानां सीताचरिते उक्ति अस्ति। काव्येषु सीताचरिताभिधेन कृताभिषेके युरसिद्रसेन शास्त्रेषु मे कारिकया नया स्यात् लालाटिका काचन विश्वनाथे। मया सीताचरितेन भगवतः विश्वनाथस्य अभिषेकः कृतः। इदानीं अलङ्कार कारिका स्वरूपेण मया लालाटिका क्रियते, नाम अवतंसनं क्रियते इति तत्र भवतः
महोपाध्यायस्य निर्मितिनिर्माणमार्मिकस्य रेवाप्रसाद द्विवेदी सनातन कवेः उक्तिः अस्ति। अभिराज राजेन्द्र मिश्रस्यापि उक्तिः तत्र भवतां प्रवर्तते। मूलं श्रीकवि कालिदास कविता श्री हर्षवाणी तनुः पत्रं श्री जयदेव देव वचनं श्री बिल्हणोक्तं सुमं श्रीमत् पंडित राजकाव्य गरिमा यस्य प्रभूतं फलं जीयाधान्त निसर्गजोयम् अभिराज राजेन्द्र कल्पद्रुमः। अयम् अभिराज राजेन्द्र कल्पद्रुमः कल्पवृक्षः अस्ति, यस्य कल्पवृक्षस्य मूलं कालिदास कविता। तनुः वा तस्य हर्षवाणी वर्तते, श्रीहर्षस्य वाणी वर्तते। पत्रं जयदेवस्य वचनं बिल्हणोक्तयः सुमानि सन्ति। पंडितराजस्य काव्यं यत्र फलस्वरूपम् अस्ति तादृशः कल्पद्रुमः आत्मानं कल्पद्रुमं कथयन्ति। तत्र भवन्तः त्रिवेणी कवयः सम्मान्याः सुगृहीताभिधानाः अभिराज राजेन्द्र मिश्र महाभागाः। अन्येषामपि यत्र तत्र प्रकीर्णाः गर्वोक्तयः प्राप्यन्ते। तत्र दामोदर कवेः काचन अत्यन्तं प्रसिद्धा गर्वोक्तिः तावत् न प्रसिद्धा परं हृदयङ्गमा। नक्षत्रं न तुरंगमो न वदतां वृन्दानिनो वन्दिनो न श्मश्रूणि न पट्टबन्ध वसनं न हि अम्बराडम्बरम् अस्त्यस्माकममन्द मन्दरगिरि प्रोद्धूत दुग्धोदति प्रेङ्खद्वीचि परम्परा परिणता वाणी तु नाणीयसि। अस्माकं सविधे राजवत् छत्रं नास्ति, तुरंगमः नास्ति, वदतां वृन्दानि न सन्ति, परं वाणी तादृशी वर्तते। तो वाणी अस्माकं अलङ्कारः प्रवर्तते। कविनां वाणी ही अलङ्कारः भवति। एते स्थूलाः अलङ्काराः न भवन्ति। यथा कदाचित् बशीर बद्र इत्याख्यस्य उर्दू कवेः एव हिन्द्या मुक्तिः अस्ति यत् खत ऐसा लिखा कि नगीने से जड़े है, खत ऐसा लिखा कि नगीने से जड़े है, ये हाथ जिसने कभी जेवर नहीं देखा। तो ये हाथ जिसने कभी जेवर नहीं देखा। तर्हि कविनां स्थूलालङ्काराः परिचिताः न भवन्ति, स्थूलालङ्कार वैभवः कविनां न भवति, परम् एतादृशाः उपमादयः सूक्ष्मालङ्काराः चिरं नाम कविनां यशः कथयन्ति, चिरं कविजनान् अवतमुसयन्ति। अतः अस्माकं वाणी तादृशी वर्तते। इत्थम् अनेकेषां कवीनाम् अनेकाः गर्वोक्तयः भवन्ति। तावत् कालः अतिक्राम्यते, अतः अन्ते स्वकीयामेव गर्वोक्तिम् अत्र मयापि काश्चन गर्वोक्तयः प्रणीताः। तासु गर्वोक्तिद्वयम्, एकां प्रकटस्वरूपाम् एकां प्रच्छन्नस्वरूपाम् अथवा एकाम् अन्योक्ति संवलितां गर्वोक्तिम् अत्र प्रस्तूय तावद् उपसन्धिर्षे। तत्र प्रकटस्वरूपा गर्वोक्ति मया क्वचन लिखिता। किंचित् किंचिद् उदञ्चितामर गिरः गर्वं वहन्तो गुरुं स्वं केचित् कविमुच्चरन्ति यदि तान् भ्रान्तान् किमा चक्ष्मः। वाक्यद्वय विज्ञान मात्रेण स्वात्मानं ये कविं कथयन्ति तान् भ्रान्तान् किमा चक्ष्मः। अस्माकं कविताब्धि लब्ध सुधया मृत्युं तिरस्कुर्वताम्, अस्माकं कविताब्धि लब्ध सुधया मृत्युं तिरस्कुर्वताम्, केषांचित् विदुषां पुरस्तु फलितः कश्चित् जिगीषोदयः। अस्माकं तु जिगीषा ये कविता समुद्रात् साहित्य समुद्रात् अमृतम् अधिगत्य अमराः सन्ति ये कवयः, इदानीम् अमरतां प्राप्ताः सन्ति, तादृशाः सुप्रसिद्धाः ये कवयः सन्ति, तान् नाम वयं जिगीषामः। अन्यत्र अस्माकं काचन रुचिः नास्ति इति। अतः ये अमराः कवयः सन्ति, ये वस्तुतः ये कवयः सन्ति, तान् प्रति अस्माकं कश्चन जिगीषोदयः फलीभूतः प्रवर्तते। ये वाक्यद्वयं विज्ञाय ये पुरतः समागच्छन्ति आत्मानं कविं कथयन्ति, तेभ्यः अयम् अञ्जलिः इति तत्र भावः। एकत्र अन्योक्ति सम्मलितापि गर्वोक्तिः मधुपज्ञा वर्तते। तत्र गण्डूष मात्र जलपातन तोग्नयो ये
प्राणान् त्यजन्ति न वयं खलु ते दरिद्राः। ये अल्पं जलं कण्डूषमात्र जलपातनतः ये अग्नयः प्राणान् त्यजन्ति तादृशः क्षुद्राः अग्नयः वयं न स्मः। अल्पीयसापि जलेन ये प्राणान् त्यजन्ति निर्वापिताः भवन्ति तादृशः वयम् अग्नयः न स्मः। अस्मानवेहि कुपितान् वडवानलान् भोः येषां भवन्ति जलधावपि जीवितानि। अस्माकं तु जीवनं समुद्रे भवति, वयं वडवानलाः स्मः। अतः अल्पीयसा जलेन वा अस्माकं मारणं कर्तुं न शक्यते, अस्माकं शमनं कर्तुं न शक्यते, तावदस्माकं तेजः प्रवर्तते। वयं वडवानलाः, जलतो अस्माकं जीवितानि भवन्ति। तादृशाः अन्योक्ति सम्मिलिताः अपि गर्वोक्तयः एकत्र पुनः गृहदीपमाश्रित्यापि काचन गर्वोक्तिः अन्योक्ति सम्मिलिता प्रणीता अस्ति। अल्पीयसापि पवनेन तमो निमग्ना ये सन्ति ते नहि वयं गृह तुच्छ दीपाः। गृहस्य ये तुच्छ दीपाः क्षुद्र दीपाः भवन्ति, अल्पीयसा अल्पेनापि पवनेन निर्वापिताः भवन्ति, वयं ते न स्मः। तर्हि वयं के अस्मानवेहि कुलजान् किल रत्नदीपान्, वयं रत्नदीपाः स्मः। ये चक्रवात समये पथदर्शकाः स्युः, चक्रवातः भवतु तदानीमपि पथदर्शकत्वेन वयं भवामः, तादृशाः वयं रत्नदीपाः स्मः इति तत्र वचनम् अस्ति। इदानीं वाक्यार्थविद्भिः बहुभाषितं चेत् काले व्यतीते भषणं भवेत्, तस्मात् सदा भाषणलोलुपां मे जिह्वां रसज्ञामपि अहम् उपसंहरामि, जिह्वां रसज्ञाम् उपसंहरामि इति भावेन भवद्भिरहं श्रुतः, तदर्थं साधुवादाः, तदर्थं धन्यवादाः। अहं सुतराम् अनुगृहीतः अस्मि, आत्मानम् अहं कृतार्थं मन्ये। सर्वेषामपि विदुषां चरणयोः पुनः एकवारं नमः कुसुमाञ्जलिं नाम कृत्वा अहम् उपसंजिहीर्षे। सर्वान् सादरं प्रणतोऽस्मि। धन्यवादाः। धन्यवादाः आचार्याः जोशीवर्याः, सहदेव जोशीवर्याः। इयमेव समीक्षा नवीना समीक्षा। वस्तुतः किं भवति न, यदा कश्चन सहृदयः काव्यम् आधारीकृत्य किमपि तत्त्वम् उपस्थापयति तदा पण्डितराजस्य सा एव गर्भोक्ति मनसि आयाति। किं सेव्यते सुमनसां मनसापि गन्धः कस्तूरिका जनन शक्तिभृता मृगे। अर्थात नवीनतया एव तस्यैव तत्त्वस्य उपस्थापनं भवति कवेः कर्म। वस्तूनि सन्ति एव, सामान्यजनः पश्यति, कवि अपि पश्यति, किन्तु कवि यदा पश्यति तस्य मानसपटले ये शब्दाः आगच्छन्ति तैव शब्दाः कविता माध्यमेन प्रकाशयन्ति। तैव शब्दाः तदा प्रायशः सर्वत्रैव नवीनतां विदन्ति, किन्तु रस हृदयात्मनां कविनां कवितासु या रसपीसला वृत्तिः अर्थात सहृदय तोषिणी या वृत्तिः सा वृत्तिस्तु अन्यत्र नावलोक्यते। एतदर्थं पण्डितराज जगन्नाथस्य एतादृशी उक्तिः। प्रायशः पण्डितराजेन यदुक्तं तत्सर्वम् आचार्यैः पूर्वमेव उक्तं, किन्तु काव्यमार्गे यदा तेषां प्रवृत्तिर्भवति तदा तु तेषां शैली, तेषां उपस्थापन प्रक्रिया, पुनश्च शब्दानां श्रवणानन्तरं मानसिकी विक्रिया यद् भवति सा तु नवीना। एतदर्थं पण्डितराजेन सम्यक् उक्तं। बहु शोभनं। सम्पूर्णतया एव काव्यशास्त्रस्य काव्यमार्गस्य इतिहासं भवान् उपस्थापितवान्। वैदिककालात् प्रारभ्य लौकिककाले कालिदासात् प्रारभ्य अस्माकं किं सहदेव जोशी प्रभुवरं यावत् ये कवयः सन्ति तेषां कवीनां गर्भोक्तिः एव भवद्भिः सम्यक्तया उपस्थापिता। तत्रापि या मानसिकी दृष्टि मनोविज्ञानं वर्तते,
अनेनैव प्रकारेण कवयः महता श्रमेण काव्यं लिखन्ति। अतः सामान्यतया काव्यानाम् अध्ययनं न करणीयम्। यथा बिल्लणादयः उक्तवन्तः यत् अवश्यमेव तत्र ये रसमार्गं जानन्ति, रसध्वनिं जानन्ति, तैव तत्र प्रवृत्ताः भवन्ति चेत् तैव स्वहृदय संवादभाज सहृदयः, न तु अन्ये सहृदयाः भवन्ति। अतः गर्भोक्ति अपि कदाचित् एकः गुणः भवति, तथा मार्जुर्य ओज प्रसादः गुणाः भवन्ति, तथैव अस्यापि गुणत्वं वर्तते। आभिः एव काव्यं प्रति पाठकस्य प्रवृत्तिर्भवति। झटित्यवरे यदि आदौ एव कवि स्वकीयां गर्भोक्तिम् उपस्थापयति तर्हि काव्ये किम् अस्ति एतादृशी प्रवृत्तिरपि तत्र अस्तु भवति। सम्यक्तया एव उपस्थापितं। नवीनः विषयः यदि वा चर्वितचर्वणं जातमितः पूर्वं बहूनां विषयाणां, किन्तु अयमेव विषयः नवीनतया एव अस्माभिः श्रुतः। प्रायशः अत्र ये सहृदयाः पाठकाः सन्ति, गवेषकाः सन्ति, ते अपि एकमेकं कविं स्वीकृत्य तत्र याः गर्भोक्तयः सन्ति तासां गर्भोक्तीनाम् उद्धरणं कृत्वा गर्भोक्तिमध्ये कवेः का मानसिकता, कुत्रचित् व्यासं निन्दति, कुत्रचित् कालिदासं निन्दति, कुत्रचित् कालिदासं प्रशंसन्ति, तथैव विचार्य अपि स्वकीयं गवेषणं कर्तुं प्रभवन्ति। अस्तु, तर्हि व्यासश्रीपटले भवतां शुभागमनं, पुनश्च साहित्य मथन तत्त्वजालानाम् उपस्थापनम् अस्माकं हृदय आह्लादकारी भवति नास्त्यतु सन्देहस्य अवसरः। वयं सर्वे तृप्ताः, वयं सर्वे सन्तुष्टाः। वयं तावत् भवतां कृते धन्यवादं व्याहरामः व्यासश्री पक्षतः। भवन्तः पुनश्च आगामिनि काले अपि अस्माकम् आमन्त्रणं स्वीकृत्य भवन्तः आगच्छन्तु। यदा भवन्तः इच्छन्ति तदापि अत्र संयुक्ताः भवन्तु। तेन बहूनां विषयाणां चर्चा भवति। तत्र अस्माकम् उपकारः स्यात्, सर्वेषामपि महते उपकाराय स्यात्। ये अत्र स्वकीयं समयं प्रदाय प्रायशः बहवः आचार्याः अत्र पश्यन्ति। चक्रधर बेहरा महोदय पण्डिचेरीतः समागताः सन्ति, ते अपि पूर्णतया भाषणं श्रुतवन्तः। सुन्दलिदेवी प्रमुखाः सन्ति, अस्माकं प्रशान्त महोदय अपि मार्गे सन्ति, किन्तु ते शृण्वन्ति। तेषाम् अधीने ये सन्ति तेषां कृते तु महान् उपकारः भवति। सुशीलादेवी अस्माकं मणिपुरराज्यतः एव वर्तन्ते। अन्येपि आचार्याः जोशी महोदयः, नयन जोशी महोदयः अपि नवीनतया समागताः सन्ति, तथैव अन्येपि आचार्याः सन्ति। अस्तु, तर्हि सर्वेषां कृते व्यासश्रीपक्षतः धन्यवादः। वाक्यं व्याहरामि। इदानीं उमाकान्तपण्डा महोदयः सम्प्रार्थन्ति शान्तिमन्त्रम् उपस्थापयति। पण्डा साहब। सर्वेभ्यो नमो नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। अस्तु, सर्वे अनम्यूट कुर्वन्तु। विश्वकल्याणार्थम् एव प्रार्थनां करिष्यामः। सर्वे भवन्तु सुखिनः, सर्वे जयतुभारतम् जयतु व्यासायनम्। सर्वेभ्यः नमो नमः। पुनर्मिलामः आगामिनि भानुवासरे। नमो नमः। अवश्यमेव पुनर्मिलामः।